मङ्गलाचरणम् आचरामः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहम् पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं लघुसिद्धान्तकौमुदीम् स्वरसन्धिप्रकरणं पठितम्। अधुना हल्सन्धिप्रकरणं वयं पठन्तः स्म। तस्मिन्नपि मया इंट्रोडक्शन टू दत्तम श्चुत्वसन्धि इत्यस्य एकं सूत्रं पठितं। तस्मात् प्राक् मया एकं स्लैड् प्रदर्शितमासीत्। तस्य भवद्भिः पारायणम् इत्यादिकं क्रियते इति मत्वा अहम् अग्रे सरामि। भवन्तः प्रतिदिनं पारायणं कुर्वन्तु। प्रतिदिनं कक्षायां पारायणं मास्तु, तत्र समयः गच्छति इति कृत्वा अस्तु। हलसन्धिप्रकरण पठनात् प्राक् केचन अंशाः तत्र ज्ञातव्याः भवन्ति। तत्र यदा यदा सन्धिं कुर्मः साक्षात् ष्टुत्वसन्धि इति तु न भवति इति मया पूर्वमेव उक्तम्। इति कृत्वा शब्दस्य किं रूपं ग्राह्यम् इति प्रश्नः भवति चेत् समासेषु तथा प्रथमैकवचने नाम प्रथमा एकवचने सामान्यतः प्रातिपदिकम् आगच्छति। तस्य ग्रहणं सर्वथा कर्तव्यम्। उदाहरणं किं? तत् इति शब्दस्य तद् इति रूपस्य ग्रहणं कर्तव्यं। यद् इति प्रातिपदिकं वर्तते। यः यौ ये इति पुल्लिङ्गे, या ये याः इति स्त्रीलिङ्गे, यत् ये यानि इति नपुंसकलिङ्गे शब्दानि तथा प्रयुज्यन्ते। कथं? साक्षात् यः इति अथवा यत् इति। ततः अग्रे कश्चन अपरः शब्दः तस्य पुरतः आगच्छति चेत् सन्धिकरणवेलायां सर्वप्रथमतः फर्स्ट स्टेप भवति, यू हैव टू गेट बैक टू दिस फॉर्म। ओके, यू कैन नॉट डू डायरेक्टली यद प्लस नेक्स्ट सम वर्ड कम्स, देन it would be like you have to get back to this form, then you have to do sandhi. Okay, how it happens we will see in this prakarana itself. Asmad, its main pratipadika, yushmad, sharad, surud, these are some words and sarvanams. Tad, yad, asmad, yushmad, these are sarvanams, and sharad, surud are the words. Okay, so whenever you find any word, you have to get back to pratipadikam, moola roopam you have to understand. Similarly, takaranta shabda marut, jagat, bhagavat, mahat, pathat, buddhimat, these are takaranta, not dakaranta. So whenever sandhi happens, jagat plus guruhu, you have to get back to jagat takara, then there would be jashtva etc. Okay, Jagat Guru, Marut, Bhagavad Gita, main pratipadikam is Bhagavat Takaranta Pratipadikam. So mainly you have to focus on main pratipadikam. Mahat, Pathat, Buddhimat, these are some forms. There are some another words like Samid, Yud, Kshud, Ap, Anushtubh, Shash, Shakaranta, Bhakaranta, Pakaranta, Dhakaranta, some pratipadika, some words. You have to remember their main form. Okay. Then sometimes there are rare words. For example, Vach is main pratipadika,
But while doing sandhi, what will happen? We have to grasp that वाक form. ठीक है, वाक ये जो उसका बन जाता है चोहो कुहु इति सूत्रेण तस्य चकारस्य क वर्गः भवति. तद अनन्तरं तत्र सन्धि कार्यं विधातव्यम् इति तस्य अर्थः. नाम अत्र तु सर्वदा मूलप्रातिपदिकं स्वीकर्तव्यं, किन्तु अत्र किञ्चित् भेदः भवति. केचन शब्दाः तादृक् वर्तन्ते. वाच् इत्यस्य वाक् इति स्वीकर्तव्यं. जलमुच् इति चकारान्त शब्द, तस्य किं कर्तव्यं? तत्र जल क्षम्यतां. हाँ, वाच् इत्यस्य वाक् इति भवति, जलमुच् इत्यस्य जलमुक् इति भवति, तथा वणिज् इति अपि च वर्गस्थः तत्र जकारः आगच्छति, तस्यापि किं भवति? वणिक् कवर्गः भवति. तस्मार्तव्यम्. इतोपि दिश् इति शकारान्त वस्तुतः प्रातिपदिकं, तस्य दिग् इति स्वीकर्तव्यं. तादृक् इति स्वीकर्तव्यं. वस्तुतः तादृश दृश् इति शब्दः प्रातिपदिकम्. अधुना विसर्गसन्धिं यदा पठामः तत्रापि अयं नियमः महत्वपूर्णः. कः? रामः इति तु अन्तिमं रूपं, तत्तु पदं वर्तते, किन्तु यदा सन्धिकरणवेलायां सन्धिवेला भवति तदा किं कर्तव्यं? रामर् इति रूपं स्वीकर्तव्यं. रामर, कृष्णर, whatever name you pick up, just add ra rather than putting visarga before doing sandhi. Okay. Similarly, harihi, it would become harir. Guruhu, it would become guruhu, gurur. क्षम्यता. इतना तो सिंपल है ना. जब भी संधि करेंगे उनके मेन प्रातिपदिक पे आप फोकस करिएगा. लेकिन च वर्ग का कोई वर्ण है किसी शब्द के अंत में, तो उसमें थोड़ा परिवर्तन होगा. च वर्ग का हमेशा क वर्ग हो जाता है चोहो कुहु सूत्रेण, तो उनमें थोड़ा सा फोकस करिएगा. जब जब वो शब्द के अंत में च वर्ग है मेन प्रातिपदिक में, उसका क वर्ग हो जाएगा. ठीक है. और दिश शकारांत कोई है तो उसका क वर्ग का तीसरा लेटर आ जाता है, ग हो जाता है. दिग ऐसा प्रयोग होगा, दृग ऐसा प्रयोग, तादृग ऐसा एक प्रयोग. और ये तीसरा वाला विसर्ग संधि में यूज होने वाला है, लेकिन मैंने अभी बता दिया, याद रहेगा आपको. ऐसा करके देखते हैं अभी. ठीक है. अभी इसके आधार पे थोड़ा सा हमने हल संधि के दो प्रकार बनाए. हल संधि ही द्विविधः. तत्र मुख्यत्वेन आदेशे इमे सर्वे आदेशाः भविष्यन्ति. प्रथमतः जष्ट्वम्. जष्ट्वं वस्तुतः अस्मिन् प्रकरणे न पाठ्यते, तत्तु सुबन्त प्रकरणे आगमिष्यति. किन्तु यदि क्रमेण पश्यामः चेत् इदं सूत्रं जष्ट्वं झलां जशन्ति इति सूत्रम् अष्टम अध्यायस्य द्वितीये पादे 39th सूत्रम् अस्ति इति कृत्वा तत् क्रमेण आदौ वर्तते. यद्यपि हल संधि प्रकरणे नास्ति लघुसिद्धान्तकौमुदौ, किन्तु अष्टाध्यायी क्रमेण यदि पश्यामः चेत् एतत् सूत्रं पूर्वं भवति इति कृत्वा पठनीयं. तथैव खरिच इत्यनेन चर्त्वं भवति, तत् अपि पठनीयं भवति पूर्वमेव इति कृत्वा तदहम् अद्य पाठयिष्यामि. अनन्तरं श्चुत्वं प्रति गच्छामि. अस्तु. श्चुत्वं, तदनन्तरं ष्टुत्वम्, अनुनासिकः संधि, परसवर्णसन्धि, पूर्वरूपसन्धि, लोपादेशसन्धि, छत्वादेशः संधि, अनुस्वारादेशसन्धि, मकारादेशसन्धि इति सर्वे आदेशाः वर्तन्ते. ततः एकः विशिष्टः प्रकारः आगम इति प्रकारः वयं पश्यामः. तत्र कुक्
टुक् धुट् तुट् तुक् गमुट् गमुट् आगमः प्रसिद्धः भवन्तः जानन्ति कदाचित् गमुडागमसन्धि खलु तस्मिन् विषये अत्र सर्वं हलसन्धिप्रकरणे पठिष्यते। एतत् स्पष्टं खलु आदेशः आगमः प्रकारद्वयं। तत्र सर्वप्रथमतया अवगन्तव्यं किं पूर्वशास्त्रं परशास्त्रं। तत्र पूर्वत्र सिद्धम् इति सूत्रं पुनः अहं बोधयामि। सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा भवति इति पङ्क्तिः अस्माभिः स्वरसन्धिप्रकरणे पठिता। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। तत् वाल् इत्यादिकं दर्शितमासीत्, भवन्तः कदाचित् स्मरेयुः। अस्तु, तेन क्रमेण यदि पश्यामः चेत् हलसन्धिमध्ये झलां जशोन्ते इति सूत्रं सर्वत्र प्रवर्तते। आदौ एतत् सूत्रमेव आगच्छति प्रथमतः। तेन किं भवति, यदि वाक्ये सत् इति शब्दः दृश्यते चेत् तस्य किं कर्तव्यं, सद् इति कर्तव्यं। केन सूत्रेण, झलां जशोन्ते इति सूत्रम्। अधुना नाम्ना एव स्मरन्तु, अग्रिम स्लाइड मध्ये अहं तस्य अर्थं बोधयिष्यामि। सत् तस्य दकारः भवति सद्, भगवत् भगवत्, अच् अज्, शश् षड्, अनुष्टुब् अनुष्टुब्, तद् तद्। तत्र अत्र तकारः अपेक्षितः। दकारस्य तकारः भवति, तकारस्य पुनः दकारः भवति अन्ते। कथं भवति सूत्रं पश्यन्तु अधुना। सूत्रमस्ति झलां जशोन्ते। भवन्तः अधुना स्मरेयुः प्रत्याहारान्। झल् प्रत्याहारे के वर्णाः आगच्छन्ति। झल् इति प्रत्याहारे के वर्णाः आगच्छन्ति। यावत् भवन्तः न वदन्ति तावत् अहम् अग्रे न सरामि अद्य। झल् नाम झ इत्युक्ते सर्वैः न, हल् इत्युक्ते सर्वं। वर्गस्य चतुर्थ तृतीय द्वितीय प्रथम प्लस ऊष्माण। करेक्ट। सो वर्गस्य चतुर्थाक्षरं, प्रत्येक वर्गस्य तृतीयाक्षरं, द्वितीयाक्षरं, प्रथमाक्षरं तथा ऊष्मस्वराः हकारः तत्र इन्क्लूड् तु भवति एव। एकवारं वदतु। जभय घड़धश जबगड़धश खपचटौ कपैशर हल नाम किं, वर्गस्य चतुर्थाक्षरं, प्रत्येक वर्गस्य चतुर्थाक्षरं तत्र भवति, तृतीयाक्षरं भवति, द्वितीयाक्षरं भवति, प्रथमाक्षरं भवति, तथा श ष स ह इति सर्वे ते तत्र भवन्ति। अस्तु, यदि ते पदस्य अन्ते भवन्ति, एतेषु कश्चन अपि यदा पदस्य अन्ते भवति चेत् तेषां स्थाने अथवा तस्य स्थाने जश् अथवा जशः इति आदेशः भवति। जश् इति प्रत्याहारे के आगच्छन्ति। जश् जब गडदश, जब ग ड। नाम किं, वर्गस्य तृतीयाक्षरं, प्रत्येक वर्गस्य तृतीयाक्षरं। सूत्रार्थः कथं ज्ञायते, यदा सप्तमी आगच्छति सूत्रे परनिमित्तं भवति। अधुना उच्यते पदान्ते, पदस्य अन्ते एव यदा झल् वर्ण भवति तदा तस्य झलः तत्र बहुवचनमपि स्वीकर्तुं शक्यते, एकवचनमपि, समस्या नास्ति। झलाम् इति बहुवचनं, जशः इति बहुवचनं कृतं। पदस्य अन्ते यदि एकः झल् वर्तते चेत् तस्य जश् भवति इति अर्थः। उदाहरणं किं, वाक् अधिक ईशः,
वाक् अधिक ईशः। अत्र सर्वप्रथमतया मुख्यप्रातिपदिकं यद्यपि वाच् इति आसीत्, किन्तु मया उक्तं किं ग्राह्यं, यदा यदा शब्दस्य अन्ते च वर्गः आयाति तत्र वाक् चोः कुः इत्यनेन वाक् इति भवति इति कृत्वा सन्धिकरणवेलायां वाक् इति स्वीकर्तव्यं, न तु वाच्। अत्र विशेषनियमः सः वाक् प्लस् ईशः इति अधुना स्थितिः वर्तते। वाक् इति पदं वर्तते, सु औजस् इत्यादि प्रत्ययाः तत्र ऐड् कृत्वा तेषां लोपः भवति। कथं भवति तत् सुबन्तप्रकरणे पठिष्यामः, अधुना मास्तु। चेत् अवशिष्यते वाक् इति शब्दः। सुबन्तादि प्रत्यये ऐड् कृताः, तस्य लोप इत्यादिकं यद्यपि अभूत् तथापि तस्य पदसंज्ञा तु अस्ति एव सुबन्तत्वात्। अधुना पदान्त वाक् शब्दः अस्ति, पदस्य अन्ते ककारः अस्ति, ककारः झल् मध्ये आगच्छति वा इति प्रश्नः। आगच्छति, आगच्छति। अधुना वाक् इति सेपरेट् पदम्, ईशः इति भिन्नं पदं। पदस्य अन्ते यदि झल् प्रत्याहारस्थ कश्चन वर्णः आयाति चेत् तस्य स्थाने कः आदेशरूपेण विधीयते? जश्। जश्। अधुना क ग्रुप् मध्ये जश् वर्णः कः? वर्गस्य तृतीयाक्षरं किम्? क ख ग। ग इति कृत्वा तत्र गकारः कर्तव्यः। केन सूत्रेण? झलां जशोन्ते। हल् सन्धि मध्ये सर्वत्र इदं सूत्रं प्रथमतया कर्तव्यम् इति नियमः कर्तव्यः। सर्वत्र यदा यदा हल् सन्धि प्रकरणम् आगच्छति तदा तदा अयं नियमः प्राथम्येन कर्तव्यः। प्रथमतया झलां जशोन्ति इति सूत्रम् आनेतव्यम्। सामान्यनियमः, सामान्यसूत्रमस्ति एतत्। अस्तु, तेन किम् अभूत्? वाग् ईशः इति भवति। हाँ, झल् इत्यस्य अर्थः वर्गस्य मया क्रमः विचित्रः स्थापितः, विपरीतः स्थापितः। प्रथमाक्षरं, द्वितीयाक्षरं, तृतीयाक्षरं, चतुर्थाक्षरं तथा षष्ठः। यथा पाणिनि सूत्रक्रमेण गच्छामः माहेश्वरसूत्रे क्रमेण चेत् वर्गस्य चतुर्थाक्षरं, तृतीयाक्षरं, द्वितीयाक्षरं, प्रथमाक्षरं प्लस् श श सः। अधुना झल् इति यद्यपि उक्तं तथापि तथा सौक्ष्म्यं तत्र वर्तते। श स तथा ह एतेषां जष्ट्वं न भवति। तथा तथैव स्मरन्तु, आधिक्येन प्रयासः मास्तु। भवन्तः स्मरन्तु, झलां जश् भवति इति स्मरन्तु, तावदेव। जष्ट्वं स्पष्टम्? ओके, अधुना अग्रिमं सूत्रम्। यदा यदा पदस्य अन्ते झल् वर्तते तस्य किं भवति? जश् भवति। किन्तु पदस्य अनन्तरं यदि अग्रे किमपि पदं वर्तते, अन्यः अपरः शब्दः यदि तस्य पुरतः वर्तते, तस्मिन् शब्दे यदि खर् प्रत्याहारः आयाति, खर् प्रत्याहार इत्यस्य अर्थः कः? सर्वेपि मृदुव्यञ्जनानि खलु? खप चटत चटतौ कपये शशसर् हल् सर्वाणि मृदुव्यञ्जनानि खलु? अहं पृष्ट्वा किञ्चित् विलम्बं स्वीकरोमि, नाम तत्र किमपि समस्या स्यात् खलु? खरि इति प्रत्याहारे मया उक्तमपि, ख फ छ ठ थ च ट त व कपय शशसर् एते सर्वेपि हार्ड कॉन्सोनेंट्स, न सॉफ्ट न, दे आर हार्ड, कठोर व्यंजनानि खलु? यदि अधुना सूत्रार्थं पश्यामः। खरि झलां चरः स्युः। इदं सूत्रं जष्ट्वसन्धेः अपवादं करोति।
इदं सूत्रं तु अस्मिन्नेव प्रकरणे पठिष्यते। अस्य सूत्रक्रमाङ्कः कः? 8,4,45 खलु। यदि पदस्य अन्ते झल् वर्तते, पदस्य अन्ते भवेत् अथवा कुत्रापि भवेत्, यत्र कुत्रापि, तस्य अनन्तरं निमित्तं किम् अस्ति? सप्तमी विभक्त्यन्तं पदं किं? खरी। खरी इत्यस्य सप्तमी एकवचनं भवति खरी इति कृत्वा मया पुनः पुनः उच्यते। हलन्तशब्दः स्मरन्तु, हलन्तशब्दं स्मरन्तु। जगत्, तस्य जगति इति सप्तमी रूपं, भूभृति इति सप्तम्यन्तं रूपं, तत्सर्वं स्मर्तव्यं। तेन स्पष्टं भविष्यति अत्र का विभक्ति। खरी इत्यत्र सप्तमी एकवचनम् अस्ति। यत्र यत्र सप्तमी एकवचनं सप्तमी आगच्छति तत्र परनिमित्तं भवति तत् विभक्तिस्थं पदम्। अधुना यदि झलां पुरतः यदि खर् प्रत्याहारस्थ कश्चन वर्णः भवति, नाम किं? कठोरव्यञ्जनं यदि अग्रे भवति चेत् जलः स्थाने जष्ट्वं न भवति, चर्त्वं भवति। चर् प्रत्याहारे के के वर्णाः आगच्छन्ति? च छ ज झ च छ ज झ ञ, राइट? च छ ज झ ञ। अरे च वर्ग नहीं बोलना वहाँ। वर्गस्य प्रत्येकं वर्गस्य प्रथमाक्षरं तत्र सूत्रं वक्तव्यं खलु। सूत्रं किम् अस्ति वदतु। च ट त क प च श स, नाम कि प्रत्येक वर्ग का पहला अक्षर क अक्षर, च अक्षर, ट प, हाँ, ये सर्वे व्यञ्जन तिथयति। नाम किं? पश्यन्तु, यदा पदस्य अन्ते झल् प्रत्याहारस्थ कश्चन वर्णः भवति, वाक् इत्यत्र पुनः झल् इति प्रत्याहारस्थ ककारः अस्ति, तस्य अनन्तरं यदि खर् प्रत्याहारस्थ कश्चन वर्णः आयाति, पकारः खर् मध्ये आगच्छति वा? खफये खफ छठ त चट तौ कप पकारः अस्ति। पकारः अस्ति इति कृत्वा खरि परे सति झलां चर् भवति। अधुना अस्य चर् कर्तव्यः चेत् प्रथमतः तत्र किम् अस्ति? ककारः तु अस्ति एव, पुनः तस्य वाक्पति इति रूपं भवति। अस्तु, किन्तु एकः अंशः ज्ञातव्यः अत्र। किं? वाक् प्लस् पति, वाक् इति शब्दः वर्तते मूलप्रातिपदिकं खलु। चकारस्य क वर्ग भवति, तत् स्वीकर्तव्यं। तत्र सर्वप्रथमतया किं सूत्रं प्रवर्तते? सामान्यसूत्रं किं? झलां जशोन्ते। तेन किं भविष्यति? अस्य ककारस्य प्रथमतया ग ग भविष्यति। ग अनन्तरम् इदं सूत्रम् आगच्छति, खरि च। अधुना चिन्तयन्तु, अत्र अहं किञ्चित् स्लैड् चेञ्ज् कृत्वा दर्शयामि। वाक् तु स्थापयामि, तस्य वाग् इति कर्तव्यं बाय् जष्ट्वसन्धि। हाँ, अधुना ज्ञायेत। तस्य वाग् इति अभूत् बाय् जष्ट्वसन्धि। तद् अनन्तरम् अस्य गकारस्य किं भविष्यति? ककारः भविष्यति, चर् भविष्यति। केन सूत्रेण? खरि च। चेत् यदा यदा तत्र एतादृशी अवस्था वर्तते सन्धिकरणवेलायां, तत्र प्राथम्येन जष्ट्वं कर्तव्यं। जष्ट्वकरण अनन्तरं तत्र द्रष्टव्यम्, अग्रे खर् प्रत्याहारस्थ कश्चन वर्णः अस्ति वा? अस्ति चेत् तस्य चर्त्वं कर्तव्यं। चर्त्वं नाम किं? प्रत्येकवर्गस्य प्रथमाक्षरं च ट त प इति, कचट त प। एतत् स्पष्टं? जिनको स्पष्ट नहीं है बोलिएगा, मैं और थोड़ा क्लियर करता हूँ। स्पष्टं खलु? आम् आम्।
अस्तु झल् नाम किं पुनः तत् सरलमस्ति चर् इति वर्गस्य प्रथमाक्षरं च ट त तत् स्मर्तव्यम् अस्तु यदा यदा हल् सन्धिप्रकरणम् आरभ्यते सर्वप्रथम किं सूत्रं झलां जशोन्ति जशोन्ते तद् अनन्तरं यदि तस्य अग्रे पदस्य अग्रे यदि कठोरव्यञ्जनम् आयाति हार्ड कॉन्सोनेंट्स if it comes if second word starts with hard consonant then you have to make it into change it into chartva खरीच खरीच खरी अधुना अस्माकं मुख्यं सूत्रं प्रथमं सूत्रम् अस्य प्रकरणस्य सूत्रं किं स्तोः श्चुनाश्चुः इति सूत्रं तस्य अर्थः अस्माभिः दृष्टः स्तोः इत्यस्य कः अर्थः सकारः तथा तु वर्ग तु इति उच्यते कुचु टु तुपु एते उदितः इति संज्ञाप्रकरणे अस्माभिः पठितं संज्ञाप्रकरणस्य यदि पारायणं क्रियते तत्र अनुदितसवर्णस्य च प्रत्ययः तत्र इयं पङ्क्ति आगच्छति कुचु टु तुपु एते उदितः तत्र उकारः ऐड् कृतः तस्य किं प्रयोजनं कु इति कथनेन क वर्गः स्वीकर्तव्यः चु इति कथनेन चु वर्गः स्वीकर्तव्यः टु इति कथनेन टु वर्गः स्वीकर्तव्यः कस्मात् किमर्थम् एतत् सर्वं कृतं तत्र लघुसूत्रं कीदृशं स्यात् अल्पाक्षरत्वं तत्र स्यात् तु इति कथनेन तत्र सर्वत्र त थ द ध द त थ द ध न इति सर्वेपि वर्णाः स्वीक्रियन्ते नाम किं तत्र लघुत्वम् आयाति स्तु इति कथनेन स्तोः इत्यस्य कः अर्थः सकारस्य तथा तवर्गस्य स्थाने इति वक्तव्यं का विभक्ति षष्ठी एकवचनं स्तु इति शब्दः तस्य प्रथमा विभक्ति भविष्यति स्तुः गुरुः गुरुवत् प्रचलति अयं शब्दः स्तुः स्तु स्तुवः स्तुं स्तु स्तून् स्तुना इत्यादिकं कृत्वा स्तोः इति षष्ठी पंचमी षष्ठी स्तोः इति भवति नाम किं यत्र यत्र षष्ठी विभक्ति आयाति सः स्थानी भवति तत्तु अस्माभिः पठितम् अस्तु श्चुः इति किं रूपं श्चुः इति प्रथमा विभक्ति एकवचनान्तरूपं यदा यदा प्रथमा विभक्ति आयाति सः केन कदाचित् आदेशरूपेण विधीयते कदाचित् आगम इत्यादि रूपेण विधीयते अत्र तु आदेशः वर्तते कः आदेशः भविष्यति शकारः तथा चु चु नाम किं च छ ज झ ञ एतत् सर्वं नाम किम् अयं स्थाने वर्तते एतस्य स्थानौ अयम् आदेशः भवति क्रमेण अस्तु किन्तु कदा उच्यते निमित्तम् अत्र किञ्चित् भिन्नं तृतीयान्तं निमित्तं यदि एतेषां संयोगः एतैः वर्णैः सह भवति जब जब ये मिलेंगे एक दूसरे को सकार के आगे शकार हो या च वर्ग हो या च वकार का संयोग किन से भी हो जाए ना तो उसके स्थान पे ये वाला आदेश हो जाता है श्चु आदेश हो जाता है सरल है हमने ये सूत्र पढ़ लिया ठीक है तेन आधारेण अनेन आधारेण सूत्रस्य अर्थः एवं कृत स्तु इत्यस्य कः अर्थः सकार तवर्गयोः सकारस्य तथा तवर्गस्य स्थाने किं श्चुः भवति श्चुः भवति नाम किं शकार च वर्गौ स्तः इति अर्थः किन्तु कदा निमित्तं किं शकार च वर्गाभ्यां योगे यदा एतेषां योगः भवति एतैः सह तदा आदेशरूपेण श्चुः विधीयते इति अर्थः उदाहरणानि दृष्टानि आसन् रामः शेते रामश्येते इत्यादिकम् अस्तु अधुना अग्रिमं सूत्रं पठितव्यं तत्र क्रमेण अस्य पारायणम् आवश्यकं मया उक्तम् आसीत् स्तोः श्चुनाश्चुः ततः श्टुनाष्टुः ततः न पदान्ताट् टो ऋणां ततः तोः शी
ततः अन्ते शात् इति यावत् मया स्थापितं। किमर्थम् एतत् स्थापितं? यतोहि शात् इति सूत्रम् अपवादसूत्रम् अस्ति। कस्य अपवादसूत्रं? स्तोहोश्चुनाश्चुः नाम श्चुत्वसन्धेः इदं सूत्रम् अपवादं करोति। कथम् अपवादं करोति? कथं तस्य अर्थः कर्तव्यः इति चेत् शात् परस्य तवर्गस्य श्चुत्वं न स्यात्। अस्तु, किन्तु अयम् अर्थः कथम् आनीतः? अष्टाध्यायी सूत्रक्रमेण यदि पश्यामः चेत् एतत् सर्वं ज्ञायते। शात् इति पञ्चम्यन्तं, किन्तु तत्र इमानि एते सर्वेपि शब्दाः कुतः आनीताः? तवर्गस्य श्चुत्वं न, इमानि पदानि कुतः आनीतानि इति चेत् तत्र श्चुः इति श्चुत्वम् अयं शब्दः एतस्मात् सूत्रात् आनीतः। स्तोहोश्चुनाश्चुः, अयं श्चुः अनुवर्तते, एतेषु सूत्रेषु अनुवर्तते, तस्य ग्रहणं कर्तव्यं। नकारस्य ग्रहणं कुतस्मात् सूत्रात् कर्तव्यम् इति चेत् न पदान्तात् टोरणाम् इत्यत्र न इति उक्तमासीत्, सः नः अनुवर्तते अत्रापि। अस्तु, तत्र तवर्गस्य ग्रहणं केन सूत्रेण कृतं? तत्र वर्तते तोहोषि नाम किं? तो नाम तवर्गस्य, तु इति शब्दः, तु वर्ग नाम तथ दधन, तस्य षष्ठी यदि कुर्मः चेत् तोः इति भवति। तस्य अर्थः कः? तवर्गस्य। ठीक है, परस्य तवर्गस्य, यदि परे तवर्गस्य वर्ग भवति, कस्य? शकारात्। शकारात् परे यदि तवर्गस्थ कश्चन वर्णः भवति चेत् तत्र श्चुत्वं न कर्तव्यम्। हाँ इति अर्थः। उदाहरणं किं पश्यामः? अनुवृत्ति कथम् आगता मया दर्शिता एव। तोः इति पदं तोषि इति सूत्रात् स्वीकृतं। श्चुः इति पदं स्तोहोश्चुनाश्चुः इत्यतः स्वीकृतं। न इति पदं न पदान्तात् टोरणाम् इति सूत्रात् स्वीकृतम्। अतः मया उक्तं पुनः पुनः अस्य पारायणं कुर्वन्तु। तेन यद्यपि भवन्तः सूत्रार्थम् अथवा अनुवृत्तिं न पठन्ति, तथापि सूत्राधारेण एव तस्य अर्थम् अवगन्तुं पारयिष्यन्ति। अस्तु, उदाहरणं किं? विश् प्लस् नः। अत्र विश् इत्यत्र शकारः अस्ति, शकारः अस्ति, तस्य अनन्तरं तवर्गस्थ कश्चन वर्णः भवति, अस्ति न, नकारः अस्ति चेत् तत्र किं न भविष्यति? वस्तुतः शकारस्य तथा नकारस्य संयोगः यदा भवति तदा स्तोहोश्चुनाश्चुः इति सूत्रेण किं प्राप्तमासीत्? पश्यन्तु, शकारः अत्र वर्तते, नकारः तवर्गे आगच्छति, तथ दधन, एतेषां संयोगः कुत्रापि भवतु, तत्र किं प्राप्तमासीत्? श्चुत्वं प्राप्तमासीत् खलु। तवर्गस्य स्थाने च वर्गः प्राप्तः आसीत्। अस्य नकारः पञ्चमः वर्णः, चकारस्य पञ्चमः वर्णः च छ ज झञ्, तत् ञकारः प्राप्तः आसीत्, किन्तु तस्य अपवादं करोति। किं वदति इदं सूत्रं? यदि शकारात् परे तवर्गस्थ कश्चन वर्णः भवति चेत् तत्र श्चुत्वं न कर्तव्यं चेत् तथैव अवशिष्यते विष्णः। विष्णः नाम किं? भाषणं। तथैव प्रसिद्धः शब्दः प्रश् अधिक नः, तत्रापि स्तोहोश्चुनाश्चुः इति सूत्रेण श्चुत्वं प्राप्तमासीत्, किन्तु शात् इति सूत्रं वदति तत्र श्चुत्वं मास्तु। अवगतं? सरलं वर्तते खलु। हाँ, इतोपि अग्रिमं सूत्रं समापयामः। सरलं वर्तते अधुना। अग्रिमं सूत्रं किं? स्तोहोश्चुनाश्चुः, तस्य अनन्तरं ष्टुनाष्टुः इति सूत्रं। ष्टुनाष्टुः अत्रापि मया स्थापितं। ष्टुनाष्टुः इत्यस्य अर्थः कथं कर्तव्यः उच्यते? स्तोः ष्टुनायोगे ष्टुः स्यात्
अधुना अस्य अर्थः भवन्तः कर्तुं शक्नुवन्ति। स्तोः इत्यस्य कः अर्थः? सकार तवर्गयोः, खलु? सकार तवर्गयोः। सकारस्य तवर्गस्य योगः यदि ष्टुना सह भवति, ष्टुना इत्यस्य कः अर्थः? शकार प्लस चौवर्ग अत्र कः वर्ग? अत्र ष्टु इति कथनेन सवर्ग शकार प्लस ट वर्ग ना? अत्र सकार प्लस वर्ग, अत्र तु स्पष्टं। अकार हाँ। वर्ग, शकार प्लस ट वर्ग। हाँ, यदि तेषां संयोगः भवति एकत्र यदा ते आगच्छन्ति तदा किं सकार तवर्गयोः स्थाने शकार टवर्गः भवति। हाँ, अधुना सः सूत्रार्थः कथम् आनीतः इति चेत् तत्र स्तोः इति पदम् एतस्मात् सूत्रात् स्तोः शुनाष्टुः इत्यस्मात् सूत्रात् अनुवर्तते। तत् अत्रापि स्वीकर्तव्यं। स्तोः ष्टुनाः ष्टुना ष्टुः स्यात् इति वक्तव्यं, खलु? हाँ, इति कृत्वा तत्र मया रेड् कृतं, किञ्चित् पिङ्क् कृतं। अस्तु, उदाहरणं किं? रामः षष्ठः इति समापयामि। निमेषे एकं। रामः षष्ठः, तत्र मया किम् उक्तं? रामः इति तु पदान्तशब्दः, रामः इति शब्दः वर्तते, किन्तु यदा सन्धिकार्यं कुर्मः तत्र प्राथम्येन किं स्वीकर्तव्यं? तत्र रकार इत्यादिकं स्वीकर्तव्यं। रामर् इति भविष्यति, रकारस्यापि सकारः भवति। अस्तु, विसर्गसन्धिप्रकरणे पठिष्यामः। अधुना रामस् इति स्वीकुर्वन्तु। रामस् प्लस षष्ठः इति रूपं वर्तते। तत्र किं कर्तव्यं? सकारस्य संयोगः षकारेण सह वर्तते इति कृत्वा परिवर्तनं कुत्र भवति? सकारे तथा तवर्गे भवति इति कृत्वा अत्र सकारस्य षकारः भवति। रामषष्ठः, मनःषष्ठानि इन्द्रियाणि इत्यादिकं। तथैव रामस् प्लस टीकते। टीकते नाम किं? गच्छति, रामः गच्छति। यदा वक्तव्यम् अहं टीके इति वक्तव्यं, नाम किम्? अहं गच्छामि। रामः टीकते। यदि डिफिकल्ट क्लिष्ट लैंग्वेज बोलनी है तो ऐसा बोलना होता है, रामः टीकते। न हे चक्रिन् त्वं ढौकसे, नाम किं? त्वं गच्छसि। हाँ, त्वं गच्छसि। अस्तु, अर्थः कः? सकारस्य षकारः भवति कदा? यदि तस्य संयोगः टवर्गस्य तः अथवा षकारेण सह भवति। अस्तु, पेश् अधिकट्टा, अत्र तवर्गस्य संयोगः षकारेण सह वर्तते। मया पूर्वमेव उक्तम्, इनका क्रम विपरीत भी हो सकता है। पहले ष्टु वर्ग का भी आ सकता है, उसके बाद